ஸ்ரீகுருभ्यो நமः. சிவாய திருச்சிற்றம்பலம். ஸ்ரீமாத்ரே நமः. மூகபஞ்சசதி பாதாரவிந்த சதகம். மகிம்ன பந்தானம் மதன பரிபந்தி பிரணயினி பிரபுர்நிர்ணேதும் தே பவதி யதமானோபி கதமஹ ததாபி श्रीकाञ्ची विकृतिरसिके कोऽपि मनसो विपाकः त्वत्पादस्तुतिविधिषु जल्पाकयति मां गळग्राही पौरन्दरपुरवनी पल्लवरुचां धृतप्राथम्यानाम् अरुणमहसामादिमगुरुः समिन्धे बन्धूकस्तबकसहयुद्ध्वा दिशि दिशि प्रसर्पन् कामाक्ष्याः चरणकिरणानामरुणिमा मरालीनां यानाभ्यसनकलनामूलगुरवे दरिद्राणां त्राणव्यतिकर सुरोद्यानतरवे तमस्काण्डप्रौढिप्रकटन तिरस्कारपटवे जनोऽयं कामाक्ष्याः चरणनलिनाय स्पृहयते वहन्ति सैन्दूरीं सरणिमवनं रामरपुरी पुरन्ध्री सीमन्ते कविकमलबालार्कसुषमा त्रयी सीमन्तिन्याः स्तनतटनिचोलारुणपटी विभान्ति कामाक्ष्याः पदनलिनकान्तिर्विजयते प्रणम्रीभूतस्य प्रणयकलहत्रस्तमनसः स्मरारातेश्चूडावियति गृहमेधी हिमकरः ययोः सान्ध्यां कान्तिं वहति सुषमाभिश्चरणयोः तयोर्मे कामाक्ष्याः हृदयमपतन्द्रं विहरताम् ययोः पीठायन्ते विबुधमुकुटीनां पटलिकाः ययोः सौधायन्ते स्वयमुदयभाजो भणितयः ययोर्दासायन्ते सरसिजभवाद्याः चरणयोः तयोर्मे कामाक्ष्याः दिनमनुवरीवर्तु हृदयम् नयन्ति सङ्कोचं सरसिजरुचं दिक्परिसरे सृजन्ति लौहित्यं नखकिरणचन्द्रार्धखचिता कवीन्द्राणां हृत्कैरवविकसनोद्योगजननी स्फुरन्ति कामाक्ष्याः चरणरुचिसन्ध्या विजयते विरावैर्माञ्जीरैः किमपि कथयन्तीव मधुरं पुरस्तादानम्रे पुरविजयिनि स्मेरवदने वयस्येव प्रौढा शिथिलयति या प्रेमकलहप्ररोहं कामाक्ष्याः चरणयुगली सा विजयते सुपर्वस्त्रीलोलालकपरिचितं षट्पदकुलैः स्फुरल्लाक्षारागं तरुणतरणिज्योतिररुणैः भृतं कान्त्यम्भोभिः विश्रुमरमरन्दैः सरसिजैः विधत्ते कामाक्ष्याः चरणयुगलं बन्धुपदवीं रजः संसर्गेऽपि स्थितमरजसामेव हृदये परं रक्तत्वेन स्थितमपि विरक्तैकशरणम् अलभ्यं मन्दानां दधदपि सदा मन्दगतितां विधत्ते कामाक्ष्याः चरणयुगमाश्चर्यलहरीम् जटाला मञ्जीरस्फुरदरुणरत्नांशुनिकरैः
निषीदन्ती मध्ये नखरुचि झरीगाङ्गपयसां जगत्त्राणं कर्तुं जननि मम कामाक्षि नियतं तपश्चर्यां धत्ते तव चरणपाथोजयुगली तुलाकोटिद्वन्द्वक्वणितभणिता भीतिवचसोः विनम्रं कामाक्षी विसृमरमः पाटलितयोः क्षणं विन्यासेन क्षपिततमसोर्मेललितयोः पुनीयान्मूर्धानं पुरहरपुरन्ध्री चरणयोः भवानि द्रुह्येतां भवनि बिडितेभ्यः मम मुहुः तमो व्यामोहेभ्यः तव जननि कामाक्षि चरणौ ययोर्लाक्षाबिन्दुस्फुरणधरणात् धूर्जटिजटाकुटीरा शोणाङ्कं वहति वपुरेणाङ्ककलिका पवित्रीकुर्युर्नः पदतलभुवः पाटलरुचः परागास्ते पापप्रशमनधुरीणाः परशिवे कणं लब्धुं येषां निजशिरसि कामाक्षि विवशाः वलन्तो व्यातन्वन्ति अहमहमिकां माधवमुखाः बलाकामालाभिः नखरुचिमयीभिः परिवृते विनम्रस्वर्णारी विकचकचकालाम्बुदकुले स्फुरन्तः कामाक्षि स्फुटदलितबन्धूकसुहृदः तटिल्लेखायन्ते तव चरणपाथोजकिरणाः सरागः सद्वेषः प्रसृमरसरोजे प्रतिदिनं निसर्गादाक्रामन् विबुधजन मूर्धानमधिकं कथङ्कारं मातः कथय पदपद्मस्तव सतां नतानां कामाक्षी प्रकटयति कैवल्यसरणिं जपालक्ष्मी शोणः जनितपरमज्ञाननलिनी विकास व्यासङ्गः विफलित जगज्जाड्यगरिमा मनःपूर्वाद्रिं मे तिलकयतु कामाक्षितरसा तमस्काण्डद्रोही तव चरणपाथोजरमणः नमस्कुर्मः प्रेङ्खन्मणिकटक नीलोत्पलमहपयोधौ रिङ्खद्भिः नखकिरणफेनैर्धवलिते स्फुटं कुर्वाणाय प्रबलचलदौर्वानलशिखावितर्कं कामाक्ष्याः सततमरुणिम्ने चरणयोः शिवे पाशायेताम् अलघुनि तमः कूपकुहरे दिनाधीशायेतां मम हृदयपाथोजविपिने नभोमासायेतां सरसकवितारीति सरिति त्वदीयौ कामाक्षी प्रसृतकिरणौ देवि चरणौ निषक्तं श्रुत्यन्ते नयनमिव सद्वृत्तरुचिरैः समैर्जुष्टं शुद्धैः अधरमिव रम्यैर्द्विजगणैः शिवे वक्षोजन्म द्वितयमिव मुक्ताश्रितमुमे त्वदीयं कामाक्षी प्रणतशरणं नौमि चरणम् नमस्या संसज्जन् नमुचि परिपन्थि प्रणयिनी निसर्गप्रेङ्खोलत् कुरलकुलकालाहिशबले नखच्छाया दुग्धोदधि पयसि ते वैद्रुमरुचां प्रचारं कामाक्षी प्रचुरयति पादाब्जसुषमा कदा दूरीकर्तुं
कटुदुरितकाकोलजनितं महान्तं सन्तापं मदनपरिपन्थिप्रियतमे क्षणात्ते कामाक्षि त्रिभुवनपरीतापहरणे पटीयां संलप्स्ये पदकमलसेवामृतरसं ययोः सान्ध्यं रोचिः सततमरुणिम्ने स्पृहयते ययोश्चान्द्रीकान्तिः परिपतति दृष्ट्वा नखरुचिं ययोः पाखोद्रेकं पिपठिषति भक्त्या किसलयं मृदिम्नः कामाक्ष्याः मनसि चरणौ तौ तनुमहे जगन्नेदं नेदं परमिति परित्यज्य यतिभिः कुशाग्रीयस्वान्तैः कुशलधिषणैः शास्त्रसरणौ गवेष्यं कामाक्षि ध्रुवमकृतकानां गिरिसुते गिरामैदं पर्यं तव चरणपद्मं विजयते कृतस्नानं शास्त्रामृतसरसि कामाक्षिनितरां दधानं वैशद्यं कलितरसमानन्दसुधया अलङ्कारं भूमेः मुनिजनमनश्चिन्मय महापयोधेरन्तस्थं तव चरणरत्नं मृगयते मनोगेहे मोहोद्भवति मिरपूर्णे मम मुहुः दरिद्राणि कुर्वन् दिनकरसहस्राणि किरणैः विधत्तां कामाक्षि प्रसृमरतमो वञ्चनचणः क्षणार्धं सान्निध्यं चरणमणिदीपो जननि ते कवीनां चेतोवन्नखररुचि सम्पर्कि विबुधश्रवन्ती श्रोतोवत् पटुमुखरितं हंसकरवैः दिनारम्भश्रीवत् नियतम् अरुणच्छाय सुभगं मदन्तः कामाक्ष्याः स्फुरतु पदपङ्केरुहयुगम् सदा किं सम्पर्कात् प्रकृतिकठिनैः नाकिमुकुटैः तटैर्निहाराद्रेरधिकमणुना योगिमनसा विभिन्ते सम्मोहं शिशिरयति भक्तान् अपि दृशाम् अदृश्यं कामाक्षि प्रकटयति ते पादयुगलं पवित्राभ्याम् अम्ब प्रकृतिमृदुलाभ्यां तव शिवे पदाभ्यां कामाक्षि प्रसभम् अभिभूतैः सचकितैः प्रवालैरम्भोजैरपि च वनवासव्रतदशाः सदैवारभ्यन्ते परिचरितनानाद्विजगणैः चिरादृश्या हंसैः कथमपि सदा हंससुलभं निरस्यन्ति जाड्यं नियतजडमध्यैकशरणम् अदोषव्यासङ्गा सततमपि दोषाप्तिमलिनं पयोजं कामाक्ष्याः परिहसति पादाब्जयुगली सुराणाम् आनन्दप्रबलनतया मण्डनतया नखेन्दुज्योत्स्नाभिः विसृमरतमः खण्डनतया पयोजश्रीद्वेषव्रतरततया त्वच्चरणयोर्विलासः कामाक्षि प्रकटयति नैशाकरदशां सितिम्ना कान्तीनां नखरजनुषां पादनलिनच्छवीनां शोणिम्ना तव जननि कामाक्षि नमने लभन्ते मन्दारग्रथित
नवबन्धूककुसुमस्रजां सामीचीन्यं सुरपुरपुरन्ध्री कचभराः स्फुरन्मध्ये शुद्धे नखकिरणदुग्धाब्धि पयसां वहन्नब्जं चक्रं दरमपि च लेखात्मकतया श्रितो मात्स्यं रूपं श्रियमपि दधानो निरुपमां त्रिधामा कामाक्ष्याः पदनलिननामा विजयते नखश्रीसन्नद्ध स्तबकनिचितः स्वैश्च किरणैः पिशङ्गैः कामाक्षि प्रकटितलसत्पल्लवरुचिः सतां गम्यः शङ्के सकलफलदाता सुरतरुः त्वदीयपादोऽयं तुहिनगिरिराजन्यतनये वषट्कुर्वन् माञ्जीरजकलकलैः कर्मलहरी हविंषि प्रोद्दण्डं ज्वलति परमज्ञानदहने महीयान् कामाक्षि स्फुटमहसि जोहोति सुधियां मनोवेद्यां मातः तव चरणयज्वा गिरिसुते महामन्त्रं किञ्चित् मणिकटकनादैर्मृदुजपन् क्षिपन् दिक्षु स्वच्छं नखरुचिमयं भास्मनरजः नतानां कामाक्षि प्रकृतिपटुरुच्चाट्य ममता पिशाचीं पादोऽयं प्रकटयति ते मान्त्रिकदशाम् उदीते बोधेन्दौ तमसि नितरां जग्मुषि दशां दरिद्रां कामाक्षि प्रकटमनुरागं विदधति सितेनाच्छाद्याङ्गं नखरुचिपटेनाङ्घ्रियुगली पुरन्ध्री ते मातः स्वयम् अभिसरत्येव हृदयं दिनारम्भः सम्पन्नलिनविपिनानाम् अभिनवो विकासो वासन्तः सुखविपिकलोकस्य नियतः प्रदोषः कामाक्षि प्रकटपरमज्ञानशशिनः चकास्ति त्वत्पादस्मरणमहिमा शैलतनये धृतच्छायं नित्यं सरसिरुहमैत्रीपरिचितं निधानं दीप्तीनां निखिलजगतां बोधजनकं मुमुक्षूणां मार्गप्रथनपटु कामाक्षि पदवीं पदन्ते पातङ्गीं परिकलयते पर्वतसुते शनैस्तीर्त्वा मोहाम्बुधिमथ समारोढुमनसः क्रमात् कैवल्याख्यां सुकृतिसुलभां सौधवलभीं लभन्ते निःश्रेणीमिव झटिति कामाक्षि चरणं पुरश्चर्याभिस्ते पुरमथनसीमन्तिनि जनाः प्रचण्डार्तिक्षोभप्रमथनकृते प्रातिभसरित्प्रवाहप्रोद्दण्डीकरण जलदाय प्रणमतां प्रदीपाय प्रौढे भवतमसि कामाक्षि चरणप्रसादोन्मुख्याय स्पृहयति जनोऽयं जननि ते मरुद्भिः संसेव्या सततमपि चाञ्चल्यरहिता सदारुण्यं यान्ति परिणतिदरिद्राणसुषमा गुणोत्कर्षान् माञ्जीरजकलकलैः तर्जनपटुः प्रवालं कामाक्ष्याः परिहसति पादाब्जयुगली जगद्रक्षा दक्षा
जलजरुचिशिक्षापटुतरा समैर्नम्या रम्या सततमभिगम्या बुधजनैः द्वयी लीलालोला श्रुतिषु सुरपालादिमुकुटीतटी सीमाधामा तव जननि कामाक्षि पदयोः गिरां दूरौ चोरौ जडिमतिमिराणां कृतजगत्परित्राणौ शोणौ मुनिहृदयलीलैकनिपुणौ नखैस्मेरौ सारौ निगमवचसां खण्डितभवग्रहोन्मादौ पादौ तव जननि कामाक्षि कलये अविश्रान्तं पङ्कं यदपि कलयन् यावकमयं निरस्यन् कामाक्षि प्रणमनजुषां पङ्कमखिलं तुलाकोटिद्वन्द्वं दधदपि च गच्छन्नतुलतां गिरां मार्गं पादो गिरिवरसुते लङ्घयति ते प्रवालं सव्रीलं विपिनविवरे वेपयति या स्फुरल्लीलं बालातपम् अधिकबालं वदति या रुचिं सान्ध्यां वन्ध्यां विरचयति या वर्धयतु सा शिवं मे कामाक्ष्याः पदनलिनपाटल्यलहरी किरञ्ज्योत्स्नारीतिं नखमुखरुचा हंसमनसां वितन्वानप्रीतिं विकचतरुणाम्भोरुहरुचिः प्रकाशः श्रीपादस्तव जननि कामाक्षि तनुते शरत्कालप्रौढिं शशिचकलचूडप्रियतमे नखाङ्कुरस्मेरद्युतिविमल गङ्गाम्भसि सुखं कृतस्नानं ज्ञानामृतम् अमलमास्वाद्य नियतम् उदञ्चन् मञ्जीरस्फुरणमणिदीपे मम मनः मनोज्ञे कामाक्ष्याः चरणमणिहर्म्ये विहरताम् भवाम्भोधौ नौकां जडिमविपिने पावकशिखाम् अमर्त्येन्द्रादीनाम् अधिमुकुटमुत्तंसकलिकां जगत्तापे ज्योत्स्नाम् अकृतकवचः पञ्जरपुटे सुखस्त्रीं कामाक्ष्याः मनसि कलये पादयुगलीं परात्मप्राकाश्य प्रतिफलन चुञ्चुः प्रणमतां मनोज्ञस्त्वत्पादो मणिमुकुरमुद्रां कलयते यदीयां कामाक्षि प्रकृतिमशृणाः शोधकदशां विधातुं चेष्टन्ते बलरिपुवधूटी कचभराः अविश्रान्तं तिष्ठन् अकृतकवचः कन्दरपुटीकुटीरान्तः प्रौढं नखरुचिसटालीं प्रकटयन् प्रचण्डं खण्डत्वं नयतु मम कामाक्षितरसा तमोवेतण्डेन्द्रं तव चरणकण्ठीरवपतिः पुरस्तात् कामाक्षि प्रचुररसमाखण्डलपुरी पुरन्ध्रीणां लास्यं तव ललितम् आलोक्य शनकैः नखश्रीभिः स्मेरा बहुवितनुते नूपुररवैः चमत्कृत्याशङ्के चरणयुगली चाटुरचनाः सरोजं निन्दन्ती नखकिरणकर्पूरशिशिरा
निषिक्तामारारेः मुकुटशशिरेखा हिमजलैः स्फुरन्ति कामाक्षि स्फुटरुचिमये पल्लवचये तवा धत्ते मैत्रीं पथिकसुदृशा पादयुगली नतानां सम्पत्तेः अनवरतम् आकर्षणजपः प्ररोहत्संसारप्रसरगरिमस्तम्भनजपः त्वदीयः कामाक्षि स्मरहरमनोमोहनजपः पटीयान्न पायात् पदनलिनमञ्जीरनिनदः वितन्वीथा नाथे मम शिरसि कामाक्षि कृपया पदाम्भोजन्यासं पशुपरिबृढप्राणदयिते पिबन्तो यन्मुद्रां प्रकटमुपकम्पापरिसरं दृशानानन्द्यन्ते नलिनभवनारायणमुखाः प्रणामोद्यद्बृन्दारकमुकुटमन्दारकलिका विलोलल्लोलम्बप्रकरमय धूमप्रचुरिमा प्रदीप्तः पादाब्जद्युतिवितति पाटल्यलहरी कृशानुः कामाक्ष्या मम दहतु संसारविपिनं वलक्षश्रीः ऋक्षाधिप शिशुसदृक्षैः तव नखैः जिघृक्षुः दक्षत्वं सरसिरुहभिक्षुत्वकरणे क्षणान्मे कामाक्षि क्षपितभवसंक्षोभगरिमा वचो वैचक्षण्यं चरणयुगली पक्ष्मलयतात् समन्तात् कामाक्षि क्षततिमिरसन्तानसुभगान् अनन्ताभिः भाभिः दिनमनुदिगन्तान् विरचयन् अहन्तायाहन्ता मम जडिमदन्तावलहरिः विभिन्तां सन्तापं तव चरणचिन्तामणिरसौ दधानो भास्वत्ताम् अमृतनिलयः लोहितवपुः विनम्राणां सौम्यः गुरुरपि कवित्वं च कलयन् गतौ मन्दः गङ्गाधरमहिषि कामाक्षि भजतां तमः केतुः मातः तव चरणपद्मो विजयते नयन्तीं दासत्वं नलिनभवमुख्यान् असुलभप्रदानाद्दीनानाम् अमरतरुदौर्भाग्यजननीं जगज्जन्मक्षेमक्षयविधिषु कामाक्षिपदयोः धुरीणामीष्टे कः तव भणितुमाहो पुरुषिकाम् जनोऽयं सन्तप्तः जननि भवचण्डांशुकिरणैः अलब्ध्वैकं शीतं कणमपि परज्ञानपयसः तमो मार्गे पान्थः तव झटिति कामाक्षि शिशिरां पदाम्भोजच्छायां परमशिवजाये मृगयते जयत्यम्ब श्रीमन्नखकिरण चीनांशुकमयं वितानं बिभ्राणे सुरमकुटसङ्घट्टमशृणे निजारुण्यक्षौमास्तरणवति कामाक्षि सुलभाबुधैः संविन्नारी तव चरणमाणिक्यभवने प्रतीमः कामाक्षि स्फुरिततरुणादित्य किरणश्रियो
मूलद्रव्यं तव चरणम् अद्रीन्द्रतनये सुरेन्द्राशाम् आपूरयति यदसो ध्वान्तमखिलं धुनीते दिग्भागानपि च महसा पाटलयते महाभाष्यव्याख्या पटुशयनम् आरोपयति वा स्मरव्यापारेष्यापि शुननिटिलं कारयति वा द्विरेफाणाम् अध्यासयति सततं वाधिवसतिं प्रणम्रान् कामाक्ष्याः पदनलिनमाहात्म्यगरिमा विवेकाम्भस्रोतस्नपनपरिपाटी शिशिरिते समीभूते शास्त्रस्मरणहल सङ्कर्षणवशात् सतां चेतः क्षेत्रे वपति तव कामाक्षि चरणः महासंवित्सस्य प्रकरवर बीजं गिरिसुते दधानो मन्दारस्तबकपरिपाटीं नखरुचा वहन् दीप्तां शोणाङ्गुलिपटलचाम्पेयकलिकाम् अशोकोल्लासं न प्रचुरयतु कामाक्षिचरणः विकासी वासन्तः समय इव ते शर्वदयिते नखां शुप्राचुर्यप्रशृमर मरालालिधवलः स्फुरन्मञ्जीरोद्यन् मरकतमखः शैवलयुतः भवत्याः कामाक्षि स्फुटचरणपाटल्यकपटः नदशोणाभिख्यो नगपतितनूजे विजयते धुनानं पङ्कौघं परमसुलभं कण्टककुलैः विकासव्यासङ्गं विदधतपराधीनमनिशम् नखेन्दुज्योत्स्नाभिः विशदरुचिकामाक्षिनितराम् असामान्यं मन्ये सरसिजमिदं ते पदयुगम् करीन्द्राय द्रुह्यति अलसगतिलीलासु विमलैपयोजैर्मात्सर्यं प्रकटयति कामं कलयते पदाम्भोजद्वन्द्वं तव ददपि कामाक्षि हृदयं मुनीनां शान्तानां कथमनिशमस्मै स्पृहयते निरस्ता शोणिम्ना चरणकिरणानां तव शिवे समिन्धाना सन्ध्यारुचिरचलराजन्यतनये असामर्थ्यादेनं परिभवितुमेतत्समरुचां सरोजानां जाने मुकुलयति शोभां प्रतिदिनम् उपादिक्षद्दाक्ष्यं तव चरणनामा गुरुरसो मरालानां शङ्के मशृणगतिलालित्यसरणौ अतस्ते निस्तन्द्रं नियतममुना सख्यपदवीं प्रपन्नं पाथोजं प्रतिदधति कामाक्षिकुतुकम् दधानैः संसर्गं प्रकृतिमलिनैः षट्पदकुलैः द्विजाधीशश्लाघा विधिषु विदधद्भिर्मुकुलतां रजोमिश्रैः पद्मैः नियतमपि कामाक्षिपदयोर्विरोधस्ते युक्तः विषमशरवैरिप्रियतमे कवित्वश्रीमिश्रीकरणनिपुणौ रक्षणचणौ विपन्नानां श्रीमन्नलिनमशृणौ शोणकिरणौ मुनीन्द्राणाम्
करणशरणौ मन्दसरणौ मनोज्ञौ कामाक्ष्याः दुरितहरणौ नौमि चरणौ परस्मात् सर्वस्मादपि च परयोः मुक्तिकरयोः नखश्रीभिः ज्योत्स्ना कलिततुलयोः ताम्रतलयोः निलीये कामाक्ष्याः निगमनुतयोः नाकिनतयोः निरस्तप्रोन्मीलन् नलिनमदयोः एव पदयोः स्वभावादन्योन्यं किसलयमपीदं तव पदं मृदिम्ना शोणिम्ना भगवति दधाते सदृशतां वने पूर्वस्येच्छा सततमवने किं तु जगतां परस्येत्थं भेदः स्फुरति हृदि कामाक्षि सुधियाम् कथं वाचालोऽपि प्रकटमणिमञ्जीरनिनदैः सदैवानन्दार्द्रान् विरचयति वाचं यमजनान् प्रकृत्या ते शोणच्छविरपि च कामाक्षि चरणः मनीषा नैर्मल्यं कथमिव नृणां मांसलयते चलतृष्णा वीची परिचलनपर्याकुलतया मुहुर्भ्रान्तस्तान्तः परमशिववामाक्षि परवान् तितीर्षुः कामाक्षि प्रचुरतरकर्माम्बुधिममुं कदाहं लप्स्येते चरणमणिसेतुं गिरिसुते विशुष्यन्त्यां प्रज्ञासरिति दुरितग्रीष्मसमय प्रभावेण क्षीणे सति मम मनः केकिनिशुचा त्वदीयकामाक्षि स्फुरितचरणाम्भोद महिमा नभो मासाटोपं नगपतिसुते किं न कुरुते विनम्राणां चेतो भवनवलभी सीम्नि चरणप्रदीपे प्राकाश्यं दधति तव निर्धूततमसि असीमा कामाक्षि स्वयमलघुदुष्कर्मलहरी विघूर्णन्ती शान्तिं शलभपरिपाटीव भजते विराजन्ती शुक्तिः नखकिरणमुक्तामणिततेः विपत्पाथोरासौ तरिरपि नराणां प्रणमतां त्वदीयकामाक्षि ध्रुवमलघुवर्णिर्भववने मुनीनां ज्ञानाग्नेः अरणिः अयमङ्घ्रिर्विजयते समस्तैः संसेव्यः सततमपि कामाक्षि विबुधैस्तुतः गन्धर्वस्त्री सुललितविपञ्चीकलरवैः भवत्या भिन्दानो भवगिरिकुलं जृम्भिततमोवलद्रोही मातः तव चरणपुरुहूतो विजयते वसन्तं भक्तानाम् अपि मनसि नित्यं परिलसद्घनच्छायापूर्णं शुचिमपि नृणां तापशमनं नखेन्दुज्योत्स्नाभिः शिशिरमपि पद्मोदयकरं नमामः कामाक्ष्याश्चरणम् अधिकाश्चर्यकरणं कवीन्द्राणां नानाभणिति गुणचित्रीकृतवच प्रपञ्च व्यापारप्रकटन कलाकौशलनिधिः अधः कुर्वन्नब्जं
सनकभृगु मुख्यैर्मुनिजनैर्नमस्यः कामाक्ष्याः चरणपरमेष्ठी विजयते भवत्याः कामाक्षि स्फुरितपदपङ्केरुह भुवां परागाणां पूरैः परिहृतकलङ्कव्यतिकरैः नतानाम् आमृष्टे हृदयमुकुरे निर्मलरुचि प्रसन्ने निःशेषं प्रतिफलति विश्वं गिरिसुते तव त्रस्तं पादात् किसलयमरण्यान्तरमगात् परं रेखारूपं कमलममुमेवाश्रितमभूत् जितानां कामाक्षि द्वितयमपि युक्तं परिभवे विदेशे वासो वा चरणगमनं वा निजरिपोः गृहीत्वा याथार्थ्यं निगमवचसां देशिककृपाकटाक्षार्कज्योतिःशमित ममताबन्धतमसः यतन्ते कामाक्षि प्रतिदिवसम् अन्तर्द्रढयितुं त्वदीयं पादाब्जं सुकृतपरिपाकेन सुजनाः जडानाम् अप्यम्ब स्मरणसमये त्वच्चरणयोः भ्रमन् मन्थक्ष्माभृत् घुमुघुमित सिन्धुप्रतिभटाः प्रसन्नाः कामाक्षि प्रसभम् अधरस्पन्दनकराः भवन्ति स्वच्छन्दं प्रकृतिपरिपक्वा भणितयः वहन्नप्यश्रान्तं मधुरनिनदं हंसकमसौ तमेवाधः कर्तुं किमिव यतते केलिगमने भवस्यैवानन्दं विदधदपि कामाक्षिचरणः भवत्यास्तद्रोहं भगवति किमेवं वितनुते यदत्यन्तं ताम्यति अलसगतिवार्तास्वपि शिवे तदेतत् कामाक्षि प्रकृतिमृदुलं ते पदयुगं किरीटैः सङ्घट्टं कथमिव सुरौघस्य सहते मुनीन्द्राणामास्ते मनसि च कथं शूचिनिशिते मनोरङ्गे मत्के विबुधजन सम्मोदजननी सरागव्यासङ्गं सरसमृदुसञ्चार सुभगा मनोज्ञा कामाक्षि प्रकटयतु लास्यप्रकरणं रणन्मञ्जीराते चरणयुगळी नर्तकवधूः परिष्कुर्वन्मातः पशुपतिकपर्दं चरणराट् पराचां हृत्पद्मं परमभणितीनाञ्च मकुटं भवाख्ये पाथोधौ परिहरतु कामाक्षि ममता पराधीनत्वं मे परिमुषित पाथोजमहिमा प्रसूनैः सम्पर्कात् अमरतरुणीकुन्तलभवैः अभीष्टानां दानात् अनिशमपि कामाक्षि नमतां स्वसङ्गात् कङ्केलिप्रसवजनकत्वेन च शिवे त्रिधा धत्ते वार्तां सुरभिरिति पादो गिरिसुते महामोहस्तेन व्यतिकर भयात् पालयति यः विनिक्षिप्तं स्वस्मिन् निजजनमनोरत्नमनिशं
सरागस्योद्रेकात् सततमपि कामाक्षि तरसा किमेवं पादोऽसौ किसलयरुचिं चोरयति ते सदा स्वादुङ्कारं विषयलहरीशालिकणिकां समास्वाद्य श्रान्तं हृदयसुखपोतं जननि मे कृपाजाले फाले क्षणमहिषि कामाक्षिरभसात् गृहीत्वा रुन्धीथाः तव पदयुगी पञ्जरपुटे धुनानं कामाक्षि स्मरणलवमात्रेण जडिमज्वरप्रौढिं गूढस्थिति निगमनैकुञ्चकुहरे अलभ्यं सर्वेषां कतिचन लभन्ते सुकृतिनः चिरादन्विष्यन्तः तव चरणसिद्धौषधमिदम् रणन्मञ्जीराभ्यां ललितगमनाभ्यां सुकृतिनां मनोवास्तव्याभ्यां मथिततिमिराभ्यां नखरुचा निधेयाभ्यां पत्या निजशिरसि कामाक्षि सततं नमस्ते पादाभ्यां कामाक्षि सततं नमस्ते पादाभ्यां नलिनमृदुलाभ्यां गिरिसुते सुरागे राकेन्दुप्रतिनिधिमुखे पर्वतसुते चिराल्लभ्ये भक्त्या शमधनजनानां परिषदा मनोभृङ्गो मत्कः पदकमलयुग्मे जननि ते प्रकामं कामाक्षि त्रिपुरहरवामाक्षि रमतां शिवे संविद्रूपे शशिशकलचूडप्रियतमे शनैर्गत्या जितसुरवरेभे गिरिसुते यतन्ते सन्तः ते चरणनलिनालानयुगले सदा बद्धुं चित्तप्रमदकरियूथं दृढतरं यशस्सूते मातः मधुरकवितां पक्ष्मलयते श्रियं दत्ते चित्ते कमपि परिपाकं प्रथयते सतां पाशग्रन्थिं शिथिलयति किं न कुरुते प्रपन्ने कामाक्ष्याः प्रणतिपरिपाटी चरणयोः मनीषां माहेन्द्रीं ककुभमिव ते कामपि दशां प्रधत्ते कामाक्ष्याः चरणतरुणादित्यकिरणः यदीये सम्पर्के धृतरसमरन्दा कवयतां परीपाकं धत्ते परिमलवती सूक्तिनलिनी पुरामारारातिः पुरमजयदम्बस्तवशतैः प्रसन्नायां सत्यां त्वयि तुहिनशैलेन्द्रतनये हतस्ते कामाक्षि स्फुरतु तरसा कालसमये समायाते मातः मम मनसि पादाब्जयुगळं पदद्वन्द्वं मन्दं गतिषु निवसन्तं हृदि सतां गिरामन्ते भ्रान्तं कृतकरहितानां परिभृढे जनानामानन्दं जननि जनयन्तं प्रणमतां त्वदीयं कामाक्षि प्रतिदिनमहं नौमि विमलम् इदं यः कामाक्ष्याः चरणनलिनस्तोत्रशतकं जपेन्नित्यं भक्त्या निखिलजगदाह्लादजनकं
स विश्वेषां वन्द्यः सकलकविलोकैकतिलकः चिरं भुक्त्वा भोगान् परिणमति चिद्रूपकलया. ஸ்ரீமாத்ரே நமः. சிவாய திருச்சிற்றம்பலம்.